ओम यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्री गुरवे नमः। अयिमान्याः सुरसरस्वती भण्डागारस्य रक्षणे पोषणे च तत्पराः व्यासश्री परिवारस्य महामान्याः सदस्याः व्यासश्री परिवारस्य पितृतुल्याः विद्वांसः आचार्य हरे कृष्ण सत्पथि महोदयाः अस्माकं पितामह तुल्य विद्वांसः भवन्ति गुरुगुरवः आचार्य प्रमोद चंद्र मिश्र महोदयाः अन्येपि भारतस्य लब्ध प्रतिष्ठ विश्वविद्यालयेषु समागताः विद्वांसः अद्य आधारपुरुषत्वेन अस्माभिः संयुक्ताः सन्ति। आचार्याः राघवेन्द्र भट्ट महोदयाः राजीव गांधी परिसरस्य सर्वेषां कृते स्वागतं व्याहरामि। अत्र भवतां साक्षात् आशीर्वादेन भगवत्याः शारदायाः आशीर्वादेन व्यासश्री परिवारस्य अयं यः कार्यक्रमः इयं या ज्ञानधारा प्रभवति सा तु अक्षुर्णाद्यापि प्रभवति। अद्य 89तमं व्याख्यानं भवति। तत्र आधारपुरुषा राघवेन्द्र भट्ट महोदयाः सन्ति। विषयः भवति अर्थचित्र विमर्शः। संयोजनार्थं समागताः सन्ति महन्तः कवयः अलङ्कारिकः आचार्याः सोमनाथ दास महोदयाः। तत्र मंगलाचरणं करिष्यन्ति आचार्याः दुर्गाशरण रथ महोदयाः। स्वागत भाषणं प्रदास्यन्ति आचार्याः प्रमोद चंद्र मिश्र महोदयाः। सर्वेषां कृते आशीर्वाद वाक्यं दास्यन्ति अस्माकं गुरूणां गुरवः आचार्य हरे कृष्ण सत्पथि महोदयाः। धन्यवादार्थं समागताः सन्ति गुरु महोदयाः सिंहनाथ गुरु महोदयाः। अतएव अहमिदानीम् अनुरुन्धे आचार्य सोमनाथ दास महोदयः कार्यक्रमम् इदं प्रारम्भयन्तु। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां। हरे कृष्ण समारंभां प्रमोद चंद्र मध्यमां व्यासश्री ज्ञान यज्ञेस्मिन् वन्दे गुरु परंपरां। बुद्धेश्वर महोत्साही सत्यनारायणान बुधान भागीरथी महाज्ञानी सुकांत विबुधान समान अरुण रंजनान श्रेष्ठान ज्येष्ठांश्चैव समागतान वन्देऽहं ज्ञान यज्ञेस्मिन् प्रतिभायाः परंपराम्। यथा ज्येष्ठ भ्रातरः विद्वांसः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः उक्तवन्तः यत् ज्ञानयज्ञोऽयम् इदानीं 89तमे सोपाने वर्तते। इदानीं शतयज्ञानां परिपूर्णार्थम् 11 सोपानानि इतोपि सन्ति। साहित्य श्रृंखलायाः चर्चा परंपरा प्रचलति। तत्र चर्चायाः प्रमुखाः मार्गदर्शकाः अद्यतन भवन्ति आचार्याः राघवेन्द्र भट्ट महाभागाः। अस्माभिः सदा सर्वदा अंतर्जाल पटले स्थित्वा ये मार्गदर्शनं कुर्वन्ति ते भवन्ति अस्मदाचार्याः गुरुवर्याः आचार्याः हरे कृष्ण शतपथि महाभागाः। नमः हरिः ओम्। असौ यासेनामरुतः परेषामभ्येतेन ओजसा स्पर्धमाना ताङ्गूहततमतापरो पूरतेन यथामि अन्यो अन्यन्न जानन् यत्र वाणाः सम्पतन्ति कुमाराविशिखा इव तन्न इन्द्रो बृहस्पतिरतीतिः शर्म यच्छतु विश्वाः शर्म यच्छतु वर्माणि ते वर्माणा छादयामि सोमस्त्वा राजा व्रतेनानुवत्ताम् गुरुवर्वर्यो वरुणस्ते कृणोतु जयन्तन्तवानो देवा मोदन्तु। हरिः ओम्। धन्यवादाः दुर्गा महोदयाः। इदानीं मंगलमय कुसुमैः समागतानां सर्वेषामपि अतिथीनां मुख्य अतिथीनां छात्राणां तत्र श्रोतॄणां च स्वागतं विधातुम् अहं निवेदयामि आचार्येभ्यः
प्रमोदचंद्र मिश्र महाभागीभ्यः अस्माकं गुरुभ्यः चतुर्मुखमुखान्धेन्द्रवनहंस वधुर्मम मानसे राजतं नित्यं सर्वसुत्वा सरस्वती। व्यासश्री परिवार पक्षतः समायोजितायाम् अस्याम् 89तम्यां व्याख्यानमालायाम् समुपस्थिताः परमवन्दनीयाः अध्यक्ष महोदयाः आचार्य हरे कृष्ण सत्पथि महोदयाः भारतवर्षस्य सर्वे प्रसिद्धाः विद्वांसः अपि च अस्माकं सर्वेषां दर्शकाः मार्गदर्शकाः विद्वत्तल्लजाः व्यासश्री परिवार पक्षतः इयं या व्याख्यानमाला आयोजिता अस्ति। अस्यां व्याख्यानमालायां वयं पश्यामः यत् धारावाहिकतया सर्वेषां विषयाणाम् आलोचनं प्रचलति। विशेषतः सम्प्रति प्रचलति काव्यतत्त्वविचारधारा। तत्र शृङ्खलिततया यथा अस्माभिः श्रुतं ध्वनितत्त्वस्य, गुणीभूतव्यङ्ग्यतत्त्वस्य, चित्रकाव्यस्य, शब्दचित्रस्य, तत्र पुनः अद्य विचार्यः विषयः वर्तते अर्थचित्रस्य। अस्तु नाम एवं भूता जा अव्याहता गतिः अस्यानुष्ठानस्य वर्तते। समग्र भारतवर्षस्य संस्कृतज्ञान यत् अनुष्ठानम् एकत्रीकृत्य स्थापयति सरस्वत्याः परमां सेवां विदत्ते। तत्र मूलकारणभूताः सन्ति अस्यानुष्ठानस्य अध्यक्षाः मार्गदर्शकाः परमवन्दनीयाः आचार्याः हरे कृष्ण सत्पथि महोदयाः। जेतु समग्रे भारतवर्षे किं समग्रे विश्वस्मिन्नपि विश्वे प्रसिद्ध संस्कृतज्ञ रूपेण न केवलं पूज्यन्ते अपितु येषां नाम स्मरणानन्तरं सर्वेषां हृदये कश्चित् अपूर्वः आह्लादः समुत्पद्यते। तादृशाः अध्यक्ष प्रवराः आचार्याः हरे कृष्ण सत्पथि महोदयाः तेषां कृते आदौ अहं स्वागतं सुस्वागतं व्याहरामि। जेषां कंठतटे लसत्यनुदिनं वाणी प्रगल्भान्विता तुच्छं वस्तुपिजे महाप्रतिभया मोदान्वितं कुर्वते। जेषां सद्वचनैर्विचार्य विषयो धत्ते द्युतिं मोहिनीम् तेषां स्वागतमातनोमि च हरे कृष्णाभिधानां सताम्। एवं भूतः आचार्याः अस्माकम् अध्यक्षाः सन्ति। जेषां कण्ठतटे लसति अनुदिनं वाणी प्रगल्भान्विता सामान्या तदेव शृण्मः तदेव अनुभवामः। तुच्छं वस्तुपिजे महाप्रगल्भ प्रतिभया मोदान्वितं कुर्वते। सामान्यं तुच्छं किमपि वस्तु भवतु परन्तु तेषां प्रतिभायोगेन तद्वस्तु अतीव मोदान्वितं जायते। वयं तस्य आनन्दम् अनुभवामः। जेषां सद्वचनैर्विचार्य विषयो धत्ते द्युतिं मोहिनीं जेषां सद्वचनैः विचार्य विषयः यः कोऽपि भवतु नाम परन्तु एकां अपूर्वां मोहिनीं द्युतिं धत्ते मोहिनीं कान्तिं धत्ते। एवं भूतः आचार्याः अस्माकम् अध्यक्षाः। भवद्भिः श्रुतं गतकार्यक्रमे सर्वेषु कार्यक्रमेषु तो वयम् अनुभवामः। गतकार्यक्रमे यदा शब्दचित्रस्य विचारः जातः तैः उपस्थापितं कथं शब्दचित्रं काव्यस्य परम प्रधान तथ्यभूतं वर्तते।
परमानंददायकं च वस्तुस्ति तत्र विचारक्रमेण ते अस्माकं समसामयिक विदुषाम् उदाहरणं पद्यादिकम् अपि तैः उपस्थापितं तैः उक्तं यत् सामान्यं वस्तु शब्दयोगेन एव मधुरतां कथं धत्ते काव्यं तदेव अनुभवन्तु भवन्तः। अतः एवं भूताः ये आचार्याः यदा कदापि यः कोऽपि विषयः भवतु, काव्यभेदः अस्तु, काव्यकारणं भवतु, काव्यस्य स्वरूप निर्णयादिकं भवतु, यत् किमपि अस्माकं अत्र आलोच्यं वस्तु वर्तते तदेव तेषाम् अपूर्वधिया एवं मोहिनीं द्युतिं धत्ते तद्वस्तु। तादृशाः ये विद्वत्प्रवराः अस्माभिः सह सन्ति, अस्माकं सर्वेषां मार्गदर्शकाः प्रचोदकाः, तेषां स्वागतं सुस्वागतं व्याहरामि। येषां कण्ठतटे लसत्यनुदिनं वाणी प्रगल्भान्विता तुच्छं वस्त्वपि ये महाप्रतिभया मोदान्वितं कुर्वते। येषां सद्वचनैर्विचार्य विषयो धत्ते द्युतिं मोहिनीं तेषां स्वागतमातनोमि च हरे कृष्णाभिधानां सताम्। अध्यक्षवर्याणां स्वागतं अस्माभिः कृतं। तदनन्तरम् अद्य विचार्यः विषयः वर्तते अर्थचित्रविमर्शः। तत्र आलोचनार्थं सूक्ष्मेक्षिकया विवेचनार्थं च अस्माभिः सह सन्ति राघवेन्द्र भट्ट महोदयाः। तेषाम् आदौ स्वागतं व्याहरामः। अर्थचित्र विमर्शार्थः मागतानां सुमेधसाम्, अर्थचित्र विमर्शार्थः मागतानां सुमेधसाम् श्रीराघवेन्द्र भट्टानां स्वागतं स्वागतं एवं भूतानां आचार्याणां स्वागतं विधाय तदनन्तरं वयं पश्यामः अस्माकं अस्मिन् पटले भारतवर्षम् एकत्रितं कथमस्ति। सर्वे विद्वांसः सर्वेषां वरिष्ठानां विश्वविद्यालयानां वरिष्ठाः आचार्याः संलग्नाः सन्ति। तेषाम् अपि स्वागतं विधातव्यं। न केवलं आचार्याः अपि तु छात्राः सन्ति, अपि तु गवेषकाः सन्ति। सर्वे एकत्रिताः भवन्ति अस्मिन् पटले। विचारधारावलये सन्ति ये बुधतल्लजाः तेषां सुस्वागतं कुर्वे विदुषां शुद्धचेतसाम्। शुद्धचेतसां विदुषां स्वागतं कुर्मः। तेव शुद्धचेतसः विद्वांसः भवन्त्येव जे अस्मिन् ज्ञानमार्गे निरन्तरं संलग्नाः सन्ति। यतः ज्ञानमार्गे केवलं सात्विकानां पदपातो नान्येषाम्। अतः तादृशानां विद्वद्वराणां स्वागतं सुस्वागतं वयं व्याहरामः। विचारधारा पटले सन्ति ये बुधतल्लजाः तेषां सुस्वागतं कुर्वे विदुषां शुद्धचेतसाम्। एवं सर्वेषां स्वागतं सुस्वागतं व्याहृत्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः आचार्याः। भवन्तः सर्वेषां स्वागतं सर्वदा कुर्वन्ति एव। अत्र भवतामपि पुनः पुनः स्वागतं विधीयते। आशुकाव्य कला चंद्र प्रमोद चंद्र विदुषां भवताम् अत्र स्वागत पुष्पाञ्जलिभिः स्वागत वचनानि विनिवेद्यन्ते। इदानीम् अस्माकं ये मार्गदर्शकाः वर्तन्ते सर्वदा पुरःभाषणेन अस्मान् प्रचोदयन्ति। ते सन्ति अस्माकम् आचार्याः हरे कृष्ण सतपति महाभागाः। तेभ्यः निवेदयामि स्व तत्र मार्गदर्शन वचोभिः अस्मान् कृतार्थयन्तु इति। धन्यवादाः, नमस्काराः।
अस्माकं परमवरेण्यः सुहृद्वराः प्रमोद मिश्र महोदयाः, सोमनाथ दास महोदयाः, बुद्धेश्वर षडंगी महोदयाः, उपस्थिताः सर्वे व्यासश्री परिवारस्य अभिवन्दनीयाः सदस्याः तथा अस्माकं आधारपुरुषाः, मुख्याः आधारपुरुषाः, अत्र अस्माकं संस्थायाः यः संयोजकः, अहं तु सर्वदा कथयामि ते भवन्ति अस्माकं कर्णधाराः, डॉक्टर बुद्धेश्वर षडंगी महोदयाः। तेषाम् अविश्रान्तसमुद्यमेन अयं कार्यक्रमः साफल्यमण्डितः संजातः भविष्यति अपि। बहवः विद्वांसः अत्र संयुक्ताः भवन्ति। वैदिकशास्त्रं, वैदिकवाङ्मयम्, उपनिषत्तत्त्वं, गीतातत्त्वं, रामायण महाभारत तत्त्वं, पौराणिकं तथ्यं तत्त्वं च आधारीकृत्य वेदांगतत्त्वं तथा च साहित्य तत्त्वम् आधारीकृत्य बहूनि व्याख्यानानि अत्र आयोजितानि सन्ति। शृङ्गवीरक्षेत्रं यत्र आदिशङ्कराचार्येण एकः मठः संस्थापितः, यस्य क्षेत्रस्य महत्त्वं भवति यत्र प्रबल तुर्यस्य प्रबल ताप प्रकोपात् संरक्षणार्थं स्वयमेव तेषां संरक्षणार्थं न तत्र मण्डूकस्थापकानां संरक्षणार्थं तेषां मण्डूकस्थापकानां नागराज स एव भवति। अत्र विश्वकविः कालिदासः, सम्राट् विक्रमादित्यश्च, तदुपरि तत्र यत् मङ्गलाचरणं कालिदासेन रघुवंशे प्रदत्तं तद्भवति शब्दार्थो काव्यम्, अर्थात् वागर्थाविव सम्पृक्तौ। शब्दं विहाय अर्थस्य परिकल्पनम् अथवा अर्थं विहाय शब्दस्य परिकल्पनम् अस्माभिः कर्तुं न शक्यते। एतदर्थं समन्वयं, मम कथनस्य अयमेव अभिप्रायः यत् समन्वयात्मकं शास्त्रमिदम्। इदं शास्त्रं समन्वयात्मकं शास्त्रम्। शृङ्गेरी पीठं भवति समन्वयात्मकं पीठम्। अतः तत्र राघवेन्द्र भट्ट महोदयाः कार्यं कुर्वन्तः सन्ति। अस्माकं परमं सौभाग्यं ते तु अद्य अर्थचित्रमाधारीकृत्य स्वकीयं भाषणम् उपस्थापयिष्यन्ति। शब्दचित्रं यथा मनोहरं भवति, अर्थचित्रम् अपि तथैव मनोहरं भवति। शब्दं विहाय अर्थस्य परिकल्पनम्, अर्थं विहाय शब्दस्य परिकल्पनम् न सम्भवति इति उभयोः सम्पर्कः शिवपार्वत्योर्मध्ये यथा सम्पर्कः तादृशः एव सम्पर्कः भवति। अतः आगच्छन्तु वयं सर्वे श्रोष्यामः, अलङ्कारशास्त्रस्य प्रचारं कुर्मः। अलङ्कारशास्त्रस्य, काव्यशास्त्रस्य प्रचारेण सहावस्थानस्य, सद्भावनायाः, सत्सङ्गस्य, समन्वयवादस्य प्रचारः अवश्यमेव भविष्यति। अत्र ये अनुसन्धातारः विद्यन्ते, ये विद्यन्ते अस्माकं तरुणाः प्रवीणाः व्यासश्री परिवारस्य सदस्याः, सर्वेषां कृते मम शुभकामनाः, शुभाकाङ्क्षाः, अभिनन्दनम्, अभिवन्दनम्, कोटिशः नमनं वन्दनं च तेषां करोमि। ये अस्माकं कनिष्ठाः विद्यन्ते तेषां कृते अस्माकं सर्वदा आशीर्वादः एव भवति। भवन्तः सर्वे परिश्रमं कृत्वा एव अध्ययनं कुर्वन्तु। परिश्रमस्य फलम् अवश्यं भवन्तः प्राप्स्यन्ति। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भू मा ते संगो स्वकर्मणि। अहं दृढतया कथयामि, बुद्धेश्वरस्य कृते अपि मम एतत् निवेदनं, यदा अस्माकं 100 व्याख्यानानां परिसमाप्तिः भवति तस्मिन् समये बुद्धेश्वर भवान् एकं कार्यं करोतु। के जनाः अस्माकं सम्पूर्णतया 100 व्याख्यानानां कृते योगदानं कृतवन्तः
तेषामेका तालिका प्रस्तुतव्या और तेषां छात्राणां कृते अहं जानामि तेभ्यः ते छात्राः अवश्यं स्वकीयं फलं प्राप्स्यन्ति और तेषां छात्राणां कृते अनुसन्धातॄणां कृते अत्र परिवारस्य सदस्यानां कृते स्वतन्त्रतया अभिनन्दनम् अस्माभिः करिष्यते। भवतु राउरकेला मध्ये भवतु अथवा श्री जगन्नाथपुर्यां भवतु अथवा तिरुपतौ भवतु देहल्यां भवतु यत्र कुत्रापि अस्तु जे नियमिततया योगदानं कृतवन्तः एतदर्थं तस्य फलम् अविकलं प्राप्स्यते। अवश्यमेव अविकलं फलं भवन्तः प्राप्स्यन्ति, अत्र सन्देहः नास्ति। भवन्तः सपरिश्रममेव कार्यं कुर्वन्तु। उद्योगिनं पुरुषसिंहमुपैति लक्ष्मी दैवेन देयमिति का पुरुषाः वदन्ति। साहित्यशास्त्रस्य वयं सर्वे अनुसन्धातारः अध्येतारः अध्यापकाः इति महत् सौभाग्यम् अस्माकं विद्यते। कालिदासं विना भारतवर्षस्य परिकल्पनं कर्तुं न शक्यते। मेघदूतं विना भारतवर्षस्य प्राकृतिकसौन्दर्यस्य अन्वेषणं वा अनुसन्धानं वा उपभोगं कर्तुं न केनापि शक्यते। विश्वकवि रवीन्द्रनाथ ठाकुर महोदयं विना कवितायाः माधुर्यम् अनुभवितुं न केनापि शक्यते। सोमदत्तेन विना सागरयात्रायाः मादकताम् अनुभवितुं वयं न समर्थाः। बाणभट्टं विना अरण्यानां सौन्दर्यराशिम् अनुभवितुं वयं न समर्थाः भवामः। अतः आगच्छन्तु अर्थचित्रविमर्शः इति विषयम् आधारीकृत्य अलङ्कारतत्त्वम् आधारीकृत्य वयं राघवेन्द्रभट्टमहोदयानां भाषणं शृणुमः। राघवेन्द्रभट्टमहोदयाः भवतां कृते सर्वेषां पक्षतः अभिनन्दनं, व्यासश्री परिवार पक्षतः अभिनन्दनम् अभिवादनं। भवतां माध्यमेन वयं राजीव गान्धी परिसरस्य अपि वन्दनं कुर्मः। भवतां माध्यमेन शृङ्गेरी पीठाधिपतेः जगद्गुरु शङ्कराचार्यस्य अपि प्रणामं वयं कुर्मः, नमनं वयं कुर्मः। अत्र राजीव गान्धी परिसरे शास्त्र चर्चा अतीव गंभीरतया भवति इति मम दृढ़ विश्वासः अस्ति, अनुभवः अपि अस्ति। आगच्छन्तु सर्वे, युक्ताः भवामः। मम एकमेव वाक्यम्, एकः एव सन्देशः, वयं सर्वदा युक्ताः भवामः, विजुक्ताः न भवामः। विजुक्ताः विजुक्तिः एव मरणं संयुक्त लाइफ डिसलोकेशन इज डेथ, डिसोसिएशन इज डेथ। अतः यदि if you get dissociated yourself from all these sacred activities, scriptural activities, yes, तत्तु जीवन मरणम् एव भवति। किन्तु भवन्तः यदि संयुक्ताः भविष्यन्ति तर्हि तदेव जीवनं, तदेव रम्यं रुचिरं नवं नवं, तदेव सस्वं मनसो महोत्सवम् इति उक्त्वा पुनरेकवारं सर्वेषाम् अनुसन्धातॄणां छात्राणां विद्यार्थिनां तरुणानामेव सदस्यानां कृते शुभाकांक्षाः शुभाशीर्वाद प्रवीणानां कृते अस्माकं नमो वाकं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। धन्यवादाः आचार्याः। अलङ्कारस्य वैशिष्ट्यं तत्रापि अर्थचित्रस्य शब्दचित्रस्य च वैशिष्ट्यं पुरस्कृत्य भवद्भिः यत् मार्गदर्शनं दत्तं तत् सर्वेषां पाठेयं भवति। तत्र अस्माभिः ज्ञायते यत् काव्यस्य भेदत्रयं मम्मटाचार्येण अङ्गीकृतम्। उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यम् इति वा चित्रकाव्यम् इति। तत्र चित्रकाव्यमपि द्विधा विभक्तमस्ति, शब्दचित्रम् अर्थचित्रम् इति। शब्दचित्रम् आश्रित्य गत व्याख्यानं विगतं तत्र समाप्तं वर्तते। इदानीम् अर्थचित्रं पुरस्कृत्य अस्माकं कृते मार्गदर्शनं दातुं समागताः वर्तन्ते आचार्याः राघवेन्द्रभट्टमहाभागाः। यथा गुरवः उक्तवन्तः, ते तत्र आदिशङ्कराचार्य शृङ्गेरी पीठस्य तत्र शृङ्गेरी पीठात् समागताः सन्ति। पुनश्च तत्र शृङ्गेरी परिसरात् राष्ट्रीय केन्द्रीय संस्कृत विश्वविद्यालयस्य शृङ्गेरी परिसरस्य आचार्याः वर्तन्ते।
यत् पीठं तत्र सदा सर्वदा चर्चया एव व्याप्तं भवति, चर्चया एव परिप्लुतं भवति। अतः समागताः इमे आचार्याः निवेद्यन्ते यत् चित्रं स्ववचोभिः अस्मान् सनातयन्तु इति। अच्छा अभी तो जो विच है हमारे अच्छा हो गया पेपर ସାର୍ ଆପଣଙ୍କର ମ୍ୟୁଟ୍ କରିଦିଅନ୍ତୁ। समवेताः विद्वांसः आचार्याः सर्व संस्कृतलोक स्मरणीयाः हरे कृष्ण शतपतिवर्याः शतपतिवर्यास्तु यथा काव्यशास्त्रे शतं पन्थानः वर्तन्ते तथा इमे संस्कृतवाङ्मयस्य शते अपि पथिषु गतिमन्तः इमे आचार्याः भवन्ति। काव्येषु कस्मिंश्चित् काव्ये माधुर्यगुणो भवति, अपरस्मिंश्च कस्मिंश्चित् ओजोगुणः भवति। प्रसादगुणस्तु सर्वरससाधारणतया भवति। एवं माधुर्यस्य पुनः ओजोगुणस्य वा क्वचित्कत्वं वयम् अवलोकयामः। किन्तु शतपतिवर्येषु अमी त्रयः अपि गुणाः अव्याहततया समृद्धाः विलसन्ति इति आचार्याणाम् इदं वैशिष्ट्यं भवति। यस्मिन् दिने शतपतिवर्याः विद्यार्थिदशायां विद्यालये पादं न्यक्षिपन्, यस्मिंश्च दिने उद्योगार्थं महाविद्यालये पादञ्च निक्षिपन्, ततः आरभ्य अद्यावधि सर्वेपि संस्कृतलोकाः हरे कृष्ण हरे कृष्ण नमोस्तुते इति संगिरन्ते इत्युक्ते आचार्याणाम् इयं महती वैदुषी तत्र कारणम् इति संस्कृतविद्वल्लोकः जानात्येव। तादृशाः इमे आचार्याः व्यासश्रियः अस्याः मार्गदर्शकाः वर्तन्ते इति भाग्यं। कश्चित् विद्वान् इति तदा परिगण्यते, कश्चित् गुरुः इति तदा परिगण्यते यस्य शिष्याः शिष्यान् निर्मान्ति, तदा एव एषः गुरुर्भवति। आचार्याणां शतपतिवर्याणां शिष्याः प्रशिष्याश्च लोके तथा प्रथितयशस्काः अलंकार संप्रदायस्य जो विरासत होती है उसको आगे लाने वाले शिष्य और प्रशिष्य इनको बनाने में सक्षम है, कटिबद्ध है। इनका कारण हमारे गुरुजी शतपति जी है। अतः शतपतिवर्याः तथा वंदनीयाः अस्माभिः व्यासश्रियः अस्याः भाग्यमिदं ते अत्र संवर्धकाः प्रतिष्ठापकाः मार्गदर्शकाः विद्यन्ते इति अहम् इदं वाक्यद्वयम् अवश्यं वक्तव्यमित्येव मत्वा आरम्भे इदम् अवोचम्। बुधेश्वर षडङ्गिवर्यास्तु ते बुधेश्वराः, बुधानाम् ईश्वराः, किञ्च बुधाः ईश्वराः येषां ते उभयथापि तत्र अर्थः तेषु संगच्छते। बुधानाम् अनेकेषां बुधानां समवायः इयं व्यासश्रीः तत्र ईश्वरत्वेन कार्यं कुर्वाणाः वर्तन्ते। किञ्च बुधाः ये श्रियां वर्तन्ते, अन्ये च भारतवर्षे विद्वांसः वर्तन्ते, ते एव एतेषाम् ईश्वराः। तथा एतेषां तेषु विद्वत्सु गौरवभावः वर्तते। मम अत्यन्तम् आत्मीयाः इमे, अतः बुधेश्वराः इमे, बुद्धेश्वराश्च। व्यासश्रीः इयं संस्था अनवरतं षडङ्गानामपि भाषण प्रवचन कार्यम् अत्र निर्वर्तयति इति कृत्वा एतस्य
संयोजकाः व्यासश्रियः संघटनायाः संयोजकाः षडङ्गी इति पदभाजः सार्थकतां भजन्ते। अन्ये च अत्र विद्वांसः अस्माकं मित्रमणयः रञ्जित् बेहरावर्याः अपि विलसन्ति चित्रपटले। स्वागतिकाः आचार्याः प्रमोदचन्द्रवर्याः सन्ति। मित्रमणयः राष्ट्रीय संस्कृतविश्वविद्यालयस्य प्रसिद्धाः विद्वानः अलङ्कारिकाः सोमदास दासवर्याः अपि अत्र विलसन्ति। एवं विद्वत्समवायः। अस्मिन् विद्वत्समवाये ममापि अद्य सौभाग्यं लब्धं यत् यथा निर्झरिण्यः गंगाम् उपेत्य आत्मनः धन्यतां प्राप्नोति, पुनः शुद्धतां च प्राप्नोति, तथा मे वाणी विद्वत्समवाये विदुषां ज्ञानगंगायां सम्मिलिता सती शुध्यतु इति धियैव अहम् अद्य अत्र आत्मानं व्यापारयामि। व्यासश्रियः महदिदं कार्यं यत् उत्तरभारतवर्षस्य उत्तरगिरौ हिमालये विद्यमाना गंगा, हिमालयतः उत्पन्नाः नद्यः क्वचित् एकत्र समुद्रं गच्छन्ति। विन्ध्यपर्वते विद्यमानाः नद्यः क्वचित् एकत्र संगमं प्राप्नुवन्ति समुद्रे। पुनः सह्यपर्वते समुत्पन्नाः नद्यः क्वचित् एकत्र दक्षिणदेशे नद्यः समुद्रं प्राप्नुवन्ति। किन्तु व्यासश्रीः इति तादृशी इयं काचित् संस्था सर्वपर्वतेषु उत्पन्नानां ज्ञाननदीनाम् एकत्रैव संगमं करोति इति व्यासश्रियः कार्यं न केवलम् इयं मम मुखस्तुतिः अपि तु वस्तुस्थितिः। तादृश कार्यविशेषं व्यासश्रीः करोति यत्र शतपतिवर्य प्रभृतयः मार्गदर्शनं कुर्वन्ति इति व्यासश्रियः कार्यविशेषः अत्यन्तं मोदावहः इति एतावता पूर्वरङ्गं सम्पन्नम्। काव्यं काव्यशास्त्रं यथा रामायणादीनि काव्यानि वाल्मीकिकविभिः महर्षिभिः महर्षितुल्यैः प्रवर्तितानि, तथैव तत् समकाले एव पैरेलली काव्यशास्त्रधारा अपि प्रवृत्ता वर्तते। भारतवर्षे संस्कृतवाङ्मयी काव्यधारायाः काव्यशास्त्रधारायाश्च महनीया काचित् परंपरा अस्माभिर्विलोक्यते, यत्र ईषन्मात्रेण वा संपृक्ततया वयं भाग्यवन्तः भवेम। काव्यं संस्कृते अनेक प्रकारेण शाखोपशाखतया अस्माभिः विलोक्यते। पद्यकाव्यं, गद्यकाव्यं, चम्पूकाव्यं, प्रमुखतया श्रव्यकाव्यं, दृश्यकाव्यं, पद्येपि महाकाव्यं, खण्डकाव्यं, नीतिकाव्यं, गीतिकाव्यं, पुनः कथायां गद्यकाव्येपि कथा, आख्यायिका, खण्डकथा, परिकथा इत्येवं रूपेण दृश्यकाव्येपि रूपकाणि, उपरूपकाणि, एवं नाना प्रकारतां यदि अवलोकयामः, आधुनिक भाषासु भारतीयासु इदानीं साहित्यकाः यान् प्रकारान् दर्शयन्ति, नूतनान् प्रकारान्, क्वचित् संस्कृत काव्यशास्त्र धारायां निर्दिष्टेषु प्रकारेषु इमे नूतनाः अपि प्रकाराः आधुनिकैः उच्यमानाः सामञ्जस्यं संवादताम् अवश्यं भजन्ते इति वयं तदवलोकनेन ज्ञातुं शक्नुमः। तेन किं ज्ञातं भवति,
अस्माकं काव्यशास्त्र परंपरा तथा परिपुष्टिं गता वर्तते आसीत् इति ज्ञातुं शक्नुमः। काव्यशास्त्र परंपरायाः पुनः अपि दार्ढ्यं सम्पादनीयमिति मम वैयक्तिकी अभीप्सा इयं काचित्। तत्र तत्र अस्माभिः इदमेव निवेद्यते। भारतवर्षे तत्र तत्र तीर्थे पठन्तः भिन्ने भिन्ने तीर्थे स्नानं कुर्वन्तः आलङ्कारिकाः दृश्यन्ते। एतेषां सर्वेषामपि अलङ्कारिकाणाम् अलङ्कारशास्त्रीय प्रस्थानेषु भवतु वैमत्यं, प्रस्थानेषु भवतु नाना प्रकारता, सिद्धान्तेषु भवतु वैमत्यं, तथापि आलङ्कारिकाणाम् एकसूत्रता। यथा शतपथिवर्यैः अधुनैव उक्तं, भारतवर्षे आलङ्कारिकाणाम् एकसूत्रता सम्पादनम् इति तु अवश्यं भवेत् इति मदीय निवेदनमिदं। व्यासश्रीः तादृशं कार्यं सफलयितुं शक्नोति। अन्यथा अन्यानि शास्त्राणि यथा मठे, गुरुकुले अथवा काशी इत्यादि नगरेषु मन्दिरेषु शास्त्राणां काचित् विलक्षणा परंपरा वर्तते। अध्यापन प्रणाली काचित् वर्तते। परंपरा इयमेव इति। वैयाकरणानाम् एका परंपरा, वेदान्तिनाम् एका परंपरा, तस्य गुरुः सः एवं गुरुशिष्य संबन्धः यथा सुदृढा, पुनः तत्र तेषां महान् विश्वासः, श्रद्धा, तथा आलङ्कारिकाणां भारतवर्षे काचित् परंपरा इदानीं नष्टप्राया अथवा नश्यन्मार्गा दृश्यते। पुनरुज्जीवनं तस्याः अपेक्षितम् इति इदमेकं निवेदनम्। यतः सुसमृद्धा इयं काव्यपरंपरा वर्तते। काव्यस्य अनेके प्रकाराः, तेषु प्रकारेषु अपि भूयसी संख्या दृश्यते काव्यानाम्। सूक्ष्मेक्षिकया काव्यविद्भिः आलङ्कारिकैः काव्यस्य तत्त्वविचारः कृतो वर्तते। तस्य तत्त्वविचारस्य सोपानक्रमेण चिन्तने क्रियमाणे दृष्टिपथमायाति अद्यतन विषयः अर्थचित्रविमर्शः। अर्थचित्रं नाम अर्थालङ्कारः। चित्रकाव्यम्, अवरकाव्यम्, अधमकाव्यम्। प्रसिद्धतया अवरकाव्यत्वेन अथवा अर्थचित्रम् इति वा नाम्ना काव्यशास्त्रे काव्यस्य अयं प्रभेदः परिगणितः वर्तते। यद् अलङ्कारः इति पदम् यदि परिशीलयामः, एतस्य अलङ्कारशब्दस्य प्रयोगे किञ्चित् वैचित्र्यमस्ति, किञ्चित् वैशिष्ट्यमस्ति। अलङ्कार पद ग्रहणपूर्वकं यदि अलङ्कार विकास यात्रां परिशीलयामः, सुदीर्घा इयं यात्रा भरतादारभ्य विकास अलङ्कार अर्थालङ्काराणां विकास यात्रा इति न अर्थः। अलङ्कार पद प्रयोगं स्वीकृत्य अलङ्कार विकास यात्रां यदि परिशीलयामः, सुदीर्घा इयं परंपरा अस्मद्दृष्टिपथम् आयाति। अलङ्कारः सौन्दर्यार्थे प्रयुक्तः, सौन्दर्यस्यैव प्राधान्यं स्वीकृत्य अलङ्कारशास्त्रं, काव्यालङ्कारशास्त्रम् इति शास्त्रपर्यायत्वेनापि पदमिदं प्रयुक्तं। गच्छता कालेन रससिद्धान्तस्य, रससम्प्रदायस्य यदि सम्यक् प्रवर्धनं, विकासः जातः, ततः प्रभृति अस्य साधनपरतया, सौन्दर्य साधनपरतया प्रयोगः इति संक्षेपतः वयम् अलङ्कार प्रयोगस्य भूमिं परिशीलयितुं शक्नुमः। एकन्तु सौन्दर्यमेव अलङ्कारः, अपरं सौन्दर्य प्राधान्यात् अलङ्कार तत् शास्त्रं, काव्यशास्त्रं
अलङ्कारशास्त्रम् अथवा काव्यालङ्कारशास्त्रम् अनन्तरं तु सौन्दर्यसाधनत्वेन अलङ्कारस्य प्रयोगः सौन्दर्यम् अलङ्कारः इति उक्त्वा वामनः तच्च दोषगुणा गुणालङ्कार हानादानाभ्याम् इति तत्र निर्दिशति। तर्हि तत्र सौन्दर्य अलङ्कारशब्दः तत्सूत्रेण सौन्दर्यमलङ्कारः इति सूत्रेण सौन्दर्यार्थे प्रयुक्तः तदग्रिमसूत्रेणैव पुनः सौन्दर्यसाधनार्थेऽपि तच्च दोषगुणालङ्कार हानादानाभ्याम् इति तत्र गुणालङ्काराणां हानादानाभ्याम् इत्यत्र अलङ्कारशब्दः यः अस्ति सः सौन्दर्यसाधनपरतया निर्दिष्टः। आनन्दवर्धनाचार्य अनन्तरं सम्यक् तत्र निर्देशः अलङ्काराणां सौन्दर्यसाधनपरतया अलङ्कारपदवाच्यता तत्र स्पष्टीकृता वर्तते। एतादृश अलङ्काराः अर्थचित्रकाव्यत्वेन रसप्रस्थानतया अथवा रसवादिभिः स्वीकृतम् अङ्गीकृतम्। अर्थचित्रं नाम चित्रशब्दस्य आलेख्यमित्यर्थः, अतः अत्र चित्रपदं प्रयुक्तम्। अर्थचित्रं नाम अर्थालङ्कारः। चित्रपदं किमर्थं प्रयुक्तम्? अन्यत्र इदं चित्रपदं नास्ति। ध्वनिकाव्यं काव्यस्य यदि त्रैविध्यं पश्यामः, ध्वनिकाव्यं, गुणीभूत व्यङ्ग्यकाव्यं, चित्रकाव्यम् इति। चित्रकाव्यम् अर्थचित्रं शब्दचित्रम् इति द्विविधं। किमर्थं चित्रपदप्रयोगः इति चेत् चित्रवत् इदं भासते, आलेख्यं यथा भासते तथा आलेख्यदर्शनेन तदात्मा फलितो भवति। चित्रदर्शनेन चित्रतुरगन्यायः स्मर्यते चेत् तुरगदर्शनं भवति तच्चित्रदर्शन माध्यमेन, तच्चित्रदर्शनद्वारा। तद्वत् इदं चित्रं शब्दचित्रं वा अर्थचित्रं वा किं करोति इत्युक्ते काव्यस्य आत्मानं दर्शयति, आत्मानं प्रकाशयति, आत्मानं शोभयति, आत्मानं व्यञ्जयति। अतः काव्यशरीरं यत् शब्दार्थयुगलमस्ति तत्र शब्दधर्मत्वेन अर्थधर्मत्वेन शब्दालङ्कारः अर्थालङ्कारश्च यः वर्तते सः चित्रपदेन तदर्थं निर्दिष्टः कार्यं करोति। अतः चित्रतुल्यत्वेन अस्य चित्रव्यवहारः विमर्शकैः स्वीक्रियते। एतादृश चित्रकाव्यं शब्दार्थ भेदेन द्विविधं। तत्र वयं अर्थचित्रमेव चिन्तयन्तः परिशीलयामः। सुदीर्घे इतिहासे अलङ्काराणाम् अर्थचित्र अलङ्काराणाम् उपमादीनां काव्ये भूयांसः प्रयोगाः। एतेषाम् अलङ्काराणां प्रयोगं विना एकं किञ्चित् काव्यं चिन्तयितुं न शक्नुमः। तथा अर्थचित्राणां काव्ये अनिवार्यता। आदिकाव्यं रामायणं परिशीलयामः, तत्रैव 50 अलङ्काराः प्रयुक्ताः। काव्यशास्त्रज्ञैः ततः परमेव अलङ्काराणां नामकरणं, अलङ्काराणां भेदकरणं च कृतमस्ति। किन्तु महाकवयः ततः पूर्वमेव काव्येषु अलङ्काराणाम् अर्थालङ्काराणां प्रयोगं कृतवन्तः इत्यनेन इदं ज्ञातं भवति काव्यस्य अयं स्वभावः। अलङ्कारः स्वभावतया एव अर्थधर्मः शब्दधर्मो वा स्वभावतया एव सन्निवेशितः काव्यं चमत्कृतिमत् करोति। तदर्थम् अलङ्काराः तथा अनुस्यूततया काव्य
प्रणयिभिः काव्यलेखकैः रामायणादारभ्य वाल्मीकि प्रभृतयः कवयः स्वीय काव्येषु अलङ्काराणां प्रयोगं कुर्वन्तः दृश्यन्ते। एवं एतेषाम् अलङ्काराणां प्रयोगभूमिः काव्यानि सुदृढा वर्तते। प्रयोगभूमिः एतेषाम् अलङ्काराणां चिन्तनपरतया, अनुशीलनपरतया, अनुसन्धानपरतया लक्षणग्रन्थाः काव्यशास्त्रीयाः ये वर्तन्ते तत्र वयं तेषां संख्यायां क्रमिकं विकासं पश्यामः। चतुरः अलङ्कारान् भरतः मुनिः, सप्तत्यधिक अलङ्कारान् आचार्यः मम्मटः, पुनः शताधिकान् 20,000 अलङ्कारान् आचार्यः दीक्षितः, अप्पय्य दीक्षितः इति एवं क्रमिक विकासम् अलङ्काराणां संख्यायां भेदोपभेद निरूपणे च परिशीलयितुं शक्नुमः। तेन अलङ्काराणां यद्यपि काव्यभेदकरणे अलङ्कारः अवरकाव्यं, तथापि अलङ्काराणां महत्ता का इति एवं काव्येषु सुदीर्घतया काव्येषु प्रयोगदर्शनेन काव्यालङ्कारशास्त्रे लक्षणग्रन्थेषु अलङ्काराणां विकासक्रमदर्शनेन च अस्माभिः इदं ग्रहीतुं शक्यते। तत्र ध्वनिकाव्यं, गुणीभूतव्यङ्ग्यकाव्यं, चित्रकाव्यं काव्यस्य भेदत्रयम् आचार्येण मम्मटेन यत् कल्पितं, तत्र चित्रकाव्यम् अथवा अवरकाव्यम् इति इदं काव्यम् अर्थचित्रं शब्दचित्रं च गृहीत्वा तेन निर्दिष्टम्। इदं तृतीयं काव्यम्। तत्र व्यङ्ग्यार्थस्य स्पर्शं विना विद्यमानम् इदं काव्यं। तत्र अव्यङ्ग्यं तु अवरम्। व्यङ्ग्यार्थस्य अव्यङ्ग्यशब्दस्य व्यङ्ग्यार्थस्य स्पष्टता न स्यात्, तादृश शब्दचित्रम् अर्थचित्रं वा अत्र परिगण्यते। एतत्तु अवरकाव्यस्य स्वरूपं तद् उदाहरणम् इत्यादिकं तु अहं तद् न कथयामि। तद् यत्र अर्थालङ्कारविषये काचित् दृष्टिः मम्मटाचार्यस्य काव्येषु अर्थालङ्काराणां स्थानं किम्, मम्मटाचार्यदृष्ट्या किम् इति एकम् अनुशीलनं करणीयमस्ति। उपकुर्वन्ति तं सन्तं ये अंगद्वारेण जातुचित् हारादिवत् अलङ्काराः ते अनुप्रासोपमादयः इति तत्र अलङ्कार सामान्य लक्षणम् उच्यते खलु। तत्र सन्तं तम् उपकुर्वन्ति। सन्तम् इत्युक्ते रसः अस्ति चेत् सम्भविनं रसम् उपकुर्वन्ति, अंगद्वारेण भवति। जातुचित् इति किञ्चित् पदं प्रयुक्तं। जातुचित् इत्युक्ते कदाचित् इति। पुनः हारादिवत्, यथा शरीरे हारादयः अलङ्काराः भवन्ति तथा उपमादयः अनुप्रासादयः शब्दगताः अर्थगताः शब्दगताः वा भूत्वा सम्भविनं रसम् उपकुर्वन्ति इति तस्य लक्षणम् उक्तम्। इदानीं काव्यसामान्यलक्षणं प्रति गच्छामः। काव्यसामान्यलक्षणम् इदमस्ति। तददोषौ सगुणौ, तददोषौ सगुणौ अनलङ्कृति, तददोषौ शब्दार्थौ सगुणौ अनलङ्कृति पुनः क्वापि। अत्र अनलङ्कृति पुनः क्वापि इति विशेषणस्य सार्थक्यं किम् इति चेत् तत्र उक्तं सर्वत्र सालङ्कारौ। तत्र सर्वत्र सालङ्कारौ इति
कथनस्य कः अभिप्रायः? काव्ये अलङ्कारः भवेत् एव, सर्वत्र सालङ्कारो, तर्हि क्वचित् स्फुटालङ्कारविरहेऽपि न काव्यत्वहानिः। तर्हि आचार्यः मम्मटः इत्थम् अभिप्रैति अलङ्कारः काव्ये नियतः स्यात्। तर्हि काव्यस्य नियतधर्मः अलङ्कारः इति अभिप्रायः सर्वत्र सालङ्कारो इति कथनेन प्रतिपादितं भवति। तर्हि काव्ये अलङ्कारः भवेदेव। यद्यपि अस्थिरधर्मः इति उच्यते खलु, तर्हि मम्मटाचार्यस्य दृष्ट्या अस्थिरधर्मो वा? तर्हि अस्थिरधर्मः चेत् सर्वत्र सालङ्कारो इति प्रयोगः कुतः? किञ्च तं सन्तम् उपकुर्वन्ति इत्यस्य आशयः कः इति चिन्तनीयम्। अतः तथा सति किं भवति, इदानीं काव्ये रसः अलङ्कारः अनयोः कीदृशी स्थितिः इति भवति इति चिन्तने क्रियमाणे तत्र किमुच्यते, एतेषां अलङ्काराणां रसानां च स्थितिः एवं वक्तुं षोडा वक्तुं शक्यते। काव्यं रसयुक्तं स्फुटालङ्कारसहितं। मम्मटदृष्ट्या अर्थालङ्कारे शब्दालङ्कारे एव स्फुटत्वम् अस्फुटत्वं च विवक्षितं। स्फुटत्वं नाम स्पष्टप्रतीयमानत्वं, स्फुटालङ्काराः अस्फुटालङ्काराः इति आचार्यः मम्मटः इत्थम् अलङ्काराणां तत् प्रतीयमानत्व स्फुटत्व अस्फुटत्वाभ्यां भेदं विनिर्दिश्य काव्य सामान्य लक्षणे तमंशमानयति। केवल अलङ्कारवत्वं विवक्षितम् इति न वदति। कथमपि कश्चित् अलङ्कारः भवेत्, स्फुटालङ्कारः भवेत्, नो चेत् अस्फुटो वा अलङ्कारः काव्ये भवेत् इति तस्य हृदयम् इति एवं युक्तिभिः ज्ञातुं शक्यते। अतः रसस्य अलङ्कारस्य एतदुभयस्य स्थितिः काव्ये कथं भवति? रसयुक्तं स्फुटालङ्कारसहितं, सरसम् अस्फुटालङ्कारसहितं, सरसम् अलङ्काररहितं, स्फुट अस्फुट तदन्यतर अलङ्काररहितं, पुनः नीरसं स्फुटालङ्कारसहितं, नीरसम् अस्फुटालङ्कारसहितं, नीरसम् अलङ्काररहितम् इति काव्ये षोडा एवं स्थितिः परिदृश्यते। तथा सति अत्र काव्यं कीदृशं मम्मटाभिप्रेतम् इति यदि परिशीलयामः, सरसं स्फुटालङ्कारसहितं नाम काव्ये रसः कश्चित् भवेत्, पुनः स्फुटालङ्कारोऽपि कश्चित् भवेत्। सः प्रभेदः, सः अभिप्रेतः। अनन्तरं द्वितीयं सरसम् अस्फुटालङ्कारसहितं, सरसम् अस्फुटालङ्कारसहितं। रसः कश्चित् भवेत्, स्फुटालङ्कार रहितमपि, रहितं चेदपि तादृशं। पुनः नीरसं स्फुटालङ्कारसहितं, रसः नास्ति चेदपि स्फुटालङ्कारः अस्ति चेत् तादृशं काव्यं। पुनः नीरसम् अस्फुटालङ्कारसहितं, रसः नास्ति, स्फुटालङ्कारोऽपि नास्ति, किन्तु अस्फुटालङ्कारः अस्ति, तर्हि तदपि नीरसम् अस्फुटालङ्कारसहितम् इति षोडा यदि रसानाम् अलङ्काराणां च स्थितिः विलोक्यते, तत्र चतुर्धा या स्थितिः दृश्यते, सा स्थितिः मम्मटाभिप्रेता इति भाति। अतः यत्र तु नास्ति रसः तत्र उक्तिवैचित्र्यमात्रम् इति तत् कथनं सङ्गच्छते।
यत्र नीरसं स्फुटालङ्कारसहितं नीरसम् अस्फुटालङ्कारसहितम् इति च काव्यस्थितिः भवति। तत्र रसः नास्ति चेदपि उक्तिवैचित्र्यमात्रम्। उक्तिः नाम तत् काव्यं, काव्यस्य वैचित्र्यं स्वीकृतमस्ति तेन। एवञ्च काव्यस्य वैचित्र्यं नाम तत् काव्यमेव स्यात्। अतः मम्मट दृष्ट्या काव्यम् अलङ्कारयुक्तमेव भवेत् इति ज्ञातं भवति। अत एव सः तत्र अग्रे रसे सत्यपि तदनुपकारकत्वं निर्दिश्यति। सोऽपि अंशः एकः अत्र ज्ञातव्यः। रसः नास्ति चेदपि अलङ्कारः स्फुटो वा अस्फुटः अस्ति चेत् तत् काव्यत्वेन सम्मतम्। विद्यमानः रसः केनचित् विद्यमानेन अलङ्कारेण उपकृतो न भवति चेदपि तदपि काव्यमेव इति द्वितीयः अंशः। रसः अस्ति किन्तु तत्र तं रसं विद्यमानः अलङ्कारः न उपकरोति इति तत्र मित्रे क्वापि गते इति उदाहरणमपि तस्यैव दत्तमस्ति। एवम् अन्ततो गत्वा रसाभावेपि रसः कथञ्चित् गौणतया भवतु, प्राधान्येन रसाभावेपि अलङ्कारः स्फुटो वा अस्फुटो वा काव्ये भवेत् इति तस्य आशयः भवति इति एवम् एतादृशदृष्ट्या ज्ञातुं शक्यते। तत्र तर्हि अस्थिरत्वम् अथवा अनियतत्वं कस्मिन् अंशे इति चेत् उपकार्योपकारभावविषये रसम् अलङ्कारः उपकरोति इति विषये रसस्य अलङ्कारः कदाचित् उपकारको भवति, कदाचित् विद्यमानोऽपि उपकारको न भवति। यथा मित्रे क्वापि गते इति अत्र उपकारको नास्ति। एतस्मिन् अंशे अलङ्कारस्य उपकार्योपकारकभावांशे अनियतत्वं, किन्तु अलङ्कारस्य काव्ये स्थितौ नियतत्वमेव वक्तव्यम् इति एतादृशचिन्तने कृते ज्ञायते। नियतत्वस्वीकारे अपरा बाधा तथा न विलोक्यते। यतोहि अयम् अलङ्कारः न निर्भूषमपि वनितामुखं न भाति इति न विभाति इति अवलोकयामः। अतः अलङ्कारः नैयत्येन भवेत्। क्वचित् रसं न शोभयति, किन्तु शब्दचमत्कारं, शब्दसौन्दर्यम्, अर्थसौन्दर्यं वा ददाति। एवञ्च तस्य जनकत्वं तु सिद्धमेव। यतः इदमुच्यते अलङ्कारः साधनार्थे प्रयुक्तः खलु, तर्हि कथम् अलङ्कारः अलङ्क्रियते अनेन इति व्युत्पत्त्यर्थः संगच्छते। कुत्र? यत्र विद्यमानेऽपि रसे तं रसं विद्यमानः अलङ्कारः न शोभयति चेत् तत्र अलङ्कारः शोभा साधकः, सौन्दर्य साधकः, साधनार्थे अलङ्कारशब्दः इति व्युत्पत्त्यर्थः सामान्य अर्थः, सामान्य लक्षणमेव अन्वितं न भवति खलु इति चेत् तत्र विद्यमानः अलङ्कारः रसस्य शोभाजनकः नास्ति चेदपि अर्थे किञ्चित् सौन्दर्यम् आनयति। अतः तस्य सौन्दर्यजनकत्वं तु उपपादयितुं शक्यते। शब्दे किञ्चित् सौन्दर्यम् आनयति, अतः सौन्दर्यजनकत्वं तु उपपादयितुं शक्यते। तस्मात् मम्मटाचार्यदृष्ट्या एवम् अलङ्कारः नियतधर्मः इति कथने बाधा नास्ति इति मम तथा भाति।
तत्र सन्ति विद्वांसः प्रमाणम् एतादृश रीत्या मम्मटाचार्येण अर्थालङ्कारः निरूपितः हारादिवद् अलङ्काराः ये अनुप्रासोपमादयः इति तत्र तृतीयकाव्यत्वेन इदं स्वीकृतम् प्रायेण काव्यस्य त्रैविध्यमेव बहुभिः आलङ्कारिकैः स्वीकृतम् ध्वनिगुणीभूतव्यङ्ग्यचित्रभेदेन रसवादिभिः अन्यैर्वा तत्र तृतीयकाव्यप्रभेदः एव अयं चित्रात्मना स्वीकृतः अत्र जगन्नाथः किञ्चित् वैमत्यं दर्शयति पण्डितराजमते तु कश्चन काव्यभेदकरणप्रकारः भिन्नः उत्तमोत्तम उत्तम मध्यम अधम भेदेन चातुर्विध्यं निरूपयति तत्र उत्तमोत्तम उत्तम विषये नाममात्रेण भेदः अन्यैः काव्यत्रैविध्यवादिभिः उत्तम मध्यम भेदौ यौ काव्यस्य स्वीकृतौ तौ पण्डितराजमते उत्तमोत्तम उत्तम भेदेन निर्दिष्टौ मध्यम अधम भेदौ पण्डितराजेन यौ निर्दिष्टौ मम्मटाचार्य प्रभृतिभिः अधम अवरकाव्यम् इति तृतीयकाव्यं यदुक्तं शब्दचित्रम् अर्थचित्रम् इति तद् द्विधा स्प्लिट् कृतं तत्र भेदः कृतः अर्थचित्रं कश्चित् प्रभेदः शब्दचित्रम् अपरः कश्चित् प्रभेदः अतः तन्मते पण्डितराजमते किं भवति काव्यस्य चातुर्विध्यं भवति तत्र सर्वात्मना शब्दचित्रस्य अर्थचित्रस्य च कश्चन लघुः भेदः स्वीकरणीयः एव भवति यद्यपि शब्दं विना अर्थः न तिष्ठति अर्थं विना शब्दः न तिष्ठति एवं तयोः सम्बन्धः नियतः नित्यः किन्तु शब्दस्वरूपम् अन्यत् अर्थस्वरूपम् अन्यत् कविप्रतिभा व्ययः अर्थे क्रियमाणः अन्य विलक्षणः कविप्रतिभा व्ययः शब्दे क्रियमाणः अतः तत्र शब्दार्थयोः उभयोः एतादृश स्वरूप भेदः पुनः कविप्रतिभा व्यय वैलक्षण्यं च परिशील्य उभय भेदद्वयमेव स्वीकरणीयम् इति यत्र व्यङ्ग्यचमत्कार असमानाधिकरणो वाच्यचमत्कार तृतीयम् इति अर्थचित्रकाव्यं तेन स्वीकृतं व्यङ्ग्यचमत्कार असमानाधिकरणः अर्थचमत्कारः अर्थचमत्कारस्य वाच्यचमत्कारस्य प्राधान्यं स्वीकृत्य वाच्यार्थः सुन्दरः एवं कुतः अयं क्रमः इति चेत् अर्थम् आदाय एव काव्यप्रभेदनिरूपणम् आरब्धम् प्रधान व्यङ्ग्य अर्थः ध्वनिकाव्यं गुणीभूत व्यङ्ग्य अर्थः मध्यमकाव्यम् एवमेव अर्थः नाम वाच्यः सः अर्थः वाच्यः अर्थः चमत्कारकारी व्यङ्ग्यार्थापेक्षया अतः स्तरः एवं भवति व्यङ्ग्यः अर्थः प्रधानश्चेत् एकः प्रभेदः अप्रधानश्चेत् अपरः प्रभेदः पुनः तच्छरीरभूतः वाच्यः अर्थः चमत्कारकारी चेत् अपरः प्रभेदः अनन्तरं शरीर अवयवः काव्य अवयवभूतः शब्दः इति प्रथमं तावत् अर्थस्यैव चिन्तनम् आदौ व्यङ्ग्यार्थस्य भवतु ततः वाच्यार्थस्य
इत्थं साकल्येन अर्थस्यैव काव्यभेदकरणे प्रथमं ग्रहणम्। अतः ध्वनिकाव्यं गुणीभूतव्यङ्ग्यकाव्यम् अर्थचित्रकाव्यम् इति तस्य स्तरः एव आयाति। तत्र शब्दचित्रस्य योजनं न सम्भवति, यतोहि अर्थमूलकतया एव प्रभेदाः निरूप्यमाणाः सन्ति। अतः तृतीय सोपाने किं भवति, अर्थचित्रमात्रं भेदत्वेन स्वीकरणीयं भवति। अतः किञ्चित् तत्र वैलक्षण्यं शब्दचित्रात् अर्थचित्रे अस्ति इति अस्ति। अतः एव उपमादयः, उपमादि अलङ्काराः अर्थचित्रत्वेन ये गृह्यन्ते ते सर्वेपि तृतीयप्रभेदेन परिगणिताः पंडितराजेन। शब्दचित्रमिति यत्र अर्थचमत्कृत्युपस्कृता शब्दचमत्कृतिः प्रधानं भवति, तत्र अर्थचमत्कृतिः अपि स्यात्, शब्दचमत्कृतिः वर्तते। अर्थचमत्कृत्यपेक्षया शब्दचमत्कृतिः प्रधानं स्यात्। अतः शब्दचमत्कार प्राधान्यं स्वीकृत्य चतुर्थ प्रभेदेन अयं परिगणितः पंडितराजेन। अतः तेन पुनः युक्तिः अपि उक्ता। अर्थचमत्कृत्यपेक्षया शब्दचमत्कृतिः भिन्ना भवति। शब्दार्थचमत्कृत्योः उभयोः एकविधत्वम् एकरूपत्वं तु वक्तुं न शक्यते इति तत्र तेन सयुक्तिकं प्रतिपादितमपि। एवं शब्दचमत्कृतिः अर्थचमत्कृतिश्च एकविधत्वेन प्राचीनैः आलङ्कारिकैः अङ्गीकृता चेदपि एकविधत्वं पंडितराजेन नानुमन्यते। तत्र इयमेव युक्तिः। युक्त्या एव पंडितराजः सर्वं निर्वहति इति कृत्वा सः हृदयं पृच्छति। प्रमाणम् अन्तःकरणं प्रमाणम् आत्मानमेव पृष्ट्वा सः अनयोः शब्दार्थयोः चमत्कारजनकत्वे ईश भेदस्तु स्फुटः एव इति निर्दिश्य, अतएव मम्मटादिभिः तत्र उल्लास्य कालकरवालवाहम् इति इत्यादि पद्यानि अर्थचमत्कार किम् एतत् स्वच्छन्दोच्छलदच्छ पुनः अर्थचित्रस्य यद् उदाहृतम् अनयोः विनिर्गतं मानदम् आत्ममन्दिरात् इति स्वच्छन्दोच्छलदच्छ इत्यनयोः भेदस्तु स्फुटः इति। यदि अत्र भेदः नाङ्गीक्रियते तर्हि ध्वनिगुणीभूतव्यङ्ग्ययोरपि ईषन्मात्रेण भेदः विद्यमानः, ईषन्मात्रेण विद्यमानः भेदः अपि नाङ्गीक्रियताम्, एकविधत्वमेव स्वीक्रियताम् इत्यपि वदन् सः अर्थचित्रस्य शब्दचित्रस्य च भेदं निर्दिशति। तत्र युक्तिः तन्मतानुरोधेन वक्तुं शक्यते। अतः तनय मैनाक गवेषण लंबीकृत जलधि जठर प्रविष्ट हिमगिरि भुजायमानाया भगवत्या भागीरथ्या सखी इति उदाहरणे उत्प्रेक्षा एव वाच्यचमत्कृति हेतुः उत्प्रेक्षा यथा वर्तते तथा मित्रात्रिपुत्रनेत्राय इत्यत्र विद्यमान अनुप्रासः अलङ्कारः शब्दचित्रं सुतरां भिन्नमेव इति शब्दगततया अर्थगततया च भेदं मत्वा शब्दधर्मम् अर्थधर्मं च इदं चित्रं भिन्नमेव मन्वानः एषः चतुर्थं भेदं शब्दचित्रस्य स्वीकृतवान् इति। एवं
तत्र चमत्कारजनकत्वे तारतम्यं स्वीकृत्य चातुर्विध्यं पंडितराजेन स्वीकृतं मम्मटादिभिः आचार्यैः पूर्ववर्तिभिः चमत्कार तारतम्य दर्शनापेक्षया शब्दार्थयोः समभावेन, यतोहि काव्यस्य शरीरं समभावेन शब्दार्थयुगलं, काव्यस्य शरीरधर्मः अथवा काव्यस्य शरीर अवयवभूतौ शब्दार्थौ समानतया शरीरत्वेन, नाम काव्यशरीरत्वं अर्थे यथा वर्तते तथैव शब्दे वर्तते, तथैव शब्देपि वर्तते। अतः शब्दस्य अर्थस्य च काव्यशरीरस्य समानतया स्थितत्वात् तत् तृतीयम् अवरकाव्यं शब्दचित्रम् अर्थचित्रं च भवति इति मम्मटस्य आचार्यस्य आशयः अस्माभिः उन्नेयः इति भाति। अयम् एकः विषयः। रसवादिभिः अर्वाचीनैः काव्यशास्त्रविद्भिः अलङ्कारः असौ सादृश्यमूलः, विरोधमूलः, शृङ्खलामूलः, न्यायमूलश्च ग्रन्थेषु निरूपितः। अलङ्कारसर्वस्वे, कुवलयानन्दे एवं। यद्यपि तैः ग्रन्थकारैः एवं सादृश्यमूलाः अलङ्काराः इति नाम्ना निर्देशः न कृतः, तथापि अलङ्काराणां निरूपणं यदि उत्तरोत्तरनिरूपणक्रमं परिशीलयामः, पूर्वापरक्रमं, सादृश्यमूलाः अलङ्काराः उपमादयः निर्दिष्टाः। उपमा, रूपकं, दीपकम् इत्येते अलङ्काराः। पुनः तैः अन्ये सादृश्यमूलालङ्कारानन्तरं यथा कुवलयानन्दे विरोधमूलाः अलङ्काराः, विरोधाभासः, विभावना, विशेषोक्तिप्रभृतयः निरूपिताः सन्ति। ततः शृङ्खलामूलाः अलङ्काराः निरूपिताः, सारालङ्कारः, कारणमालालङ्कारः, एकावली, एवं शृङ्खला तत्र दृश्यते। अलङ्काराणाम् अलङ्कारत्वं यदि परिशीलयामः, तेन सादृश्यमूलकाः केचन, विरोधमूलकाः केचन, शृङ्खलामूलाः केचन, न्यायमूलाः अन्ते। न्यायाः तर्कन्यायाः भवन्ति, वाक्यन्यायाः भवन्ति, लोकन्यायाश्च भवन्ति। तान् त्रिविधानपि न्यायान् स्वीकृत्य अलङ्काराः चमत्कृति जनकतया अलङ्काराः भवन्ति इत्यतः तत्र न्यायमूलकाः अलङ्काराः अपि निरूपिताः। केचन एव सूक्ष्म व्याजोक्तिपिहितादयः अलङ्काराः एतेषु पूर्वोक्तेषु चतुर्ष्वपि भेदेषु नान्तर्भवन्ति। तत्र सादृश्यं वा, विरोधो वा, शृङ्खला वा अथवा न्यायो वा न लक्ष्यते। अनियततया केचन पञ्चशः अलङ्काराः सूक्ष्म व्याजोक्तिपिहित प्रभृतयः दृश्यन्ते। अतः एतत् परिशील्य व्याख्याकृद्भिः आलङ्कारिकैः अन्यैः एवं अर्थालङ्काराः, अर्थचित्रं सादृश्यमूल, विरोधमूल, शृङ्खलामूल, न्यायमूल, अनियतमूल कतया भेदाः भवन्ति इति निरूपितम्। इत्थं साकल्येन एते सर्वेपि अलङ्काराः शोभां शोभां जनयन्ति। उत्कर्षहेतवः प्रोक्ताः, शोभाकारणरूपाः गुणालङ्काररीतयः। अतः काव्यस्य आत्मतत्त्वं यो रसः इति सम्प्रति रसवादः एव प्राधान्येन स्वीक्रियमाणः काव्यशास्त्रजगति, तत्र तस्य काव्यात्मनः रसस्य पोषणं कुर्वन्ति अर्थालङ्काराः इत्यतः
अर्थालङ्काराणाम् इतरां काव्ये स्थानं वैशिष्ट्यं माहात्म्यं च अभ्युपगन्तव्यमस्ति। यत्र कविबुभुत्सवः अपि अथवा कवयः आधुनिकाः अपि किञ्चित् रसं पोषयताम् अलङ्काराणाम् उपयोगं योजनं कुर्वन्तः दृश्यन्ते आधुनिके जगति। केचन कवयः तादृश रसं विनापि शब्दधर्मत्वेन अर्थधर्मत्वेन च एतादृशान् प्रसिद्धान् अलङ्कारान् योजयन्तो दृश्यन्ते। अतः कथञ्चिदपि अलङ्काराः काव्ये वैशिष्ट्यं स्थानं च भजन्त एव। तस्मात् रसः भवतु क्वचित् मा वा भवतु, शब्दालङ्कारः वैचित्र्यम् आनयति, अर्थालङ्कारोऽपि वैचित्र्यम् आनयति इति धियैव अस्माभिः इदं स्मर्तव्यम्। आनन्दवर्धनाचार्येण उक्तम्, अलङ्काराः सहस्रशः अलङ्काराः निर्दिष्टाः, पुनः गच्छता कालेन अन्येपि अलङ्काराः सम्भविष्यन्ति इति तत्र कवेः प्रतिभावैशिष्ट्येन अलङ्काराणां संख्यायाम् इयत्ता इति नास्ति। अन्यत्र सूत्राणां संख्यायाम् इयत्ता भवेत् अथवा प्रमाणानां संख्यायाम् इयत्ता भवेत्, किन्तु काव्य सौन्दर्य वर्धन विषये अर्थालङ्काराणां शब्दालङ्काराणां वा नैयत्यं तु न भवत्येव काव्यविद्भिः। अत एव तत् स्पष्टतया उक्तमेव, इते संख्यायां तु नियतता अलङ्काराणां न वर्तते। तस्मात् गच्छता कालेन विद्वांसः लोकशास्त्रकाव्याद्यवेक्षणात् काव्यं लिखन्तः नूतनान् अलङ्कारानपि उद्भावयितुं शक्नुवन्ति इत्यतः अलङ्काराणां नाम अर्थचित्रस्य एवं शब्दचित्रस्य वा अलङ्काराणां तत्पोषकतया काव्यात्मपोषकतया काव्ये प्रयोगाः विशृङ्खलमतिभिः कविभिः निरन्तरं क्रियन्त एव। तस्मात् अनन्ता इयं परम्परा, महती इयं परम्परा अर्थचित्रस्य काव्ये वर्तते इति अहम् एतावदेव मदीयं वाग्व्यापारं कृत्वा अवसरं दत्तवद्भ्यः भवद्भ्यः भूयो भूयः हार्दं धन्यवादम् अर्पयन् विरमामि। नमस्कारः। धन्यवादाः आचार्याः। भवद्भिः साधु प्रतिपादितम् अलङ्कारस्य लक्षणतः प्रारभ्य काव्ये अलङ्कारस्य स्थानं कथं वर्तते, पुनश्च काव्यभेदेषु चित्रालङ्कारस्य कथं विचारविमर्शः प्रचलितः अस्ति, चित्रालङ्कारस्य भेदद्वयं कथं सूक्ष्मेक्षिकया पण्डितराजेन तत्र कृतं वर्तते, तत् सरसगङ्गाधरे, तत् सर्वं भवद्भिः सम्यक् परिशीलितम्। अर्थालङ्कारस्य किं वैशिष्ट्यम् अस्ति तदपि भवद्भिः आलोचितम्। आदौ भवद्भिः उक्तं यत् भवन्तः आत्मनः वैदुष्यधारां तत्र गङ्गानद्यां यथा नद्यः प्रवहन्त्यः गङ्गायां प्रविशन्ति, गङ्गायाः पवित्रताम् अनुभवन्ति, अपि च गङ्गायाः शुद्धतां प्राप्नुवन्ति, तथैव भवन्तः अपि वैदुष्यधारां तत्र ज्ञानगङ्गायाम् अस्यां व्यासश्री ज्ञानगङ्गायाम् अस्यां संयोज्य आत्मानं धन्यं कृतवन्तः इति उक्तवन्तः। अहमत्र एकं निवेदयितुम् इच्छामि। तत्र गङ्गा इदानीं मलिना जाता, गङ्गाजलं दूषितम् इति अस्माकम् आचार्यैः
हरे कृष्ण शतपथि महाभागैः एकं काव्यं रचितं गंगाजलं दूषितमिति। तत्र किमर्थं दूषितम् इत्युक्ते तत्र याः धाराः प्रविशन्ति, मलिनाः धाराः प्रविशन्ति, तदर्थम् एव गंगाजलं तत्र दूषितं वर्तते। एवमेव व्यासगंगा, व्यासश्री परिवारस्य इयं गंगा ज्ञानगंगा एतावता न दूषिता। किमर्थम् इत्युक्ते भवादृशाः पवित्रतमाः नद्यः अत्र संयोजिताः सन्ति, संलग्नाः वर्तन्ते। अतः भवतां वाग्वैदुष्य धारया यद्यपि गंगा पवित्रतमा अस्ति, तथापि इतोपि पवित्रतमा जाता, यतः भवन्तः अत्र समायोजिताः। पुनः एकसूत्रतायाः विषयेपि भवद्भिः उक्तं यत् सर्वेपि आलङ्कारिकाः एकसूत्रेण बद्धाः भवेयुः इति। अन्यत्र शास्त्रेषु तत्र व्याकरणं भवतु, दर्शनं भवतु, अन्येषु शास्त्रेषु यथा गुरुपरम्परया शास्त्राणां तत्र संरक्षणं क्रियते, पुनश्च तत्र एकसूत्रेण सर्वेपि शास्त्रीयाः विद्वांसः बद्धाः भवन्ति, तथैव अलङ्कारशास्त्रे काव्यशास्त्रे न दृश्यते इति भवद्भिः उक्तं। सम्यक् उक्तं भवद्भिः। उपकारकत्वात् अलङ्कारः सप्तमम् अङ्गम् इत्यपि उच्यते, अस्यापि शास्त्रत्वम् अस्ति। परन्तु अस्य परिसरः यथा विस्तृतः वर्तते, तथा अन्यस्य शास्त्रस्य परिसरः तथा विस्तृतः नास्ति। सर्वेषां छात्राणां रुचिः साहित्यशास्त्रं प्रति भवति। सर्वे छात्राः अत्र योजिताः भवन्ति, पठन्त्यपि साहित्यशास्त्रं स्वीकृत्य नैके छात्राः तत्र कदाचित् नियुक्तिमपि प्राप्नुवन्ति साहित्यशास्त्रस्य अधिकाः छात्राः। अतः भवतां वचनानुरोधेन सर्वैः एकसूत्रेण बद्धाः तत्र सर्वेपि बद्धाः भवेयुः। तत्र भवद्भिः समालोचितेषु एकः अंशः तत्र आलोचितः, सम्यक् रूपेण भवद्भिः प्रतिपादितः यत् अलङ्काराः कदाचित् स्फुटाः कदाचित् अस्फुटाः इति। तत्र पुनः क्वापि इति पदस्य व्याख्यानं कृत्वा अलङ्कारस्य वैशिष्ट्यं यद् उक्तं मम्मटाचार्येण तस्य स्पष्टीकरणं भवद्भिः बहु सम्यक् रूपेण च सोढा तत्र विभज्य नीरस स्फुट, नीरस अस्फुट, नीरस स्फुटास्फुट इति एवं प्रकारेण यः विचारः भवता नूतनतया प्रस्तुतः तत्र सम्यक् रूपेण भवद्भिः प्रस्तुतः। पुनश्च काव्ये अलङ्काराणां स्थितिः इति सन्दर्भे नियतः अनियता स्थितिः वा इति सन्दर्भे भवद्भिः अपि विचारः प्रस्तुतः। वस्तुतः यदा चित्रालङ्कारस्य प्रसङ्गः आगच्छति, चित्रकाव्यस्य प्रसङ्गः आगच्छति, तदा मम्मटार्थमिति तत्र गुणस्य लक्षणं वदति। ये रसस्यागिनो धर्माः शौर्यादय इवात्मनः उत्कर्षहेतवस्ते स्युः अचलस्थितयः गुणाः। नियतस्थितयः भवन्ति गुणाः। गुणानां स्थितिः नियततया रसेन साकं वर्तते। परन्तु परवर्ती पर्याये यदा अलङ्कारस्य लक्षणं क्रियते तदा किमुच्यते? ये तत्र शब्दार्थयोरस्थिरा ये धर्माः शोभातिशायिनः हारादिवद् अलङ्काराः तेनुप्रासोपमादयः। अनुप्रासः शब्दालङ्कारः, उपमादयः अर्थालङ्काराः भवन्ति। तत्र ते अस्थिराः धर्माः रसस्य भवन्ति। शब्दार्थयोः अस्थिराः धर्माः भवन्ति, अस्थिराः भवन्ति, कदाचित् तिष्ठन्ति कदाचित् गच्छन्ति। तत्र तेषां स्थितिः नियता न भवति। अस्थिराः ते धर्माः तत्र भवन्ति। एतेषाम् उपयोगः कथम् इत्युक्ते, कदाचित् मम्मटाचार्यः काव्यस्य यत् लक्षणं कृतवान् तत्र रसस्य विषये किमपि न वदति। तत्र रसस्य कथं स्थितिः भवति, रसस्य वा काव्ये कीदृशी परिभाषा भवति अग्रे वदति, परन्तु काव्यलक्षणे तस्य सन्निवेशनं, रसस्य सन्निवेशनं तेन न कृतम्। अतः परवर्तिकाले साहित्यदर्पणकारः आनन्दबाई तत्र विश्वनाथकविराजः तस्य खण्डनं कृत्वा वदति, तत्र अलङ्काराः, गुणाः, दोषाः एते सर्वेपि तत्र आत्मस्थानीयत्वं स्वरूपाधायकानि तत्त्वानि एतानि न भवन्ति। तत्र कदाचित् अलङ्कारे स्वरूपाधायकं तत्त्वम्, उत्कर्षाधायकं तत्त्वम् इति तत्त्वस्य भेदद्वयं क्रियते। स्वरूपाधायकं तत्त्वं तु केवलं रसः एव भवति।
रसः इति पदेन रस्यते आस्वाद्यते इति व्युत्पत्त्या भावः भावाभासः रसाभासः इति भावसन्तिः भावोदयः भावसबलता इत्यादयः अपि तत्र गृह्यन्ते। ते तु तत्र स्वरूपाधायकानि तानि तत्त्वानि भवन्ति। अन्यानि यानि तत्त्वानि सन्ति तत्र गुणः भवतु अलङ्कारः भवतु रीतयः भवन्तु ते तु उत्कर्षाधायक तत्त्वानि इति उच्यन्ते। उत्कर्षहेतवः प्रोक्ताः गुणालङ्कार रीतयः इति तेन उक्तम्। रसस्य उत्कर्षहेतवः भवन्ति इति। रसः अस्ति चेत् सम्यक्, यदि अस्ति तर्हि तत्परतया एव एतेषां सन्निवेशनं करणीयम् इति आनन्दवर्धनाचार्यः अपि भवति। विवक्षा तत्परत्वेन नङ्गित्वेन कदाचन काले च ग्रहणत्यागौ, काले च ग्रहणं काले च त्यागः इत्युक्ते अस्थिराः धर्माः एव अत्र अनियताः एव भवन्ति तत्र अलङ्काराः इति स्पष्टतया ज्ञायते। पुनश्च एते उत्कर्षहेतवः भवन्ति। तेन सह वक्रोक्तिजीवितकारस्य खण्डनमपि, वक्रोक्तिः अलङ्काररूपेण भवति तस्य च उत्कर्षहेतुत्वम् एव स्वीक्रियते न तु स्वरूपाधायकत्वमिति तेन उक्तम्। अलङ्कारः ध्वनेः अपि भेदविमर्शसमये तत्र यदा रसध्वनिः वस्तुध्वनिः अलङ्कारध्वनिः इति उच्यते तत्र रसध्वनिः एव स्वरूपाधायकं तत्त्वं भवति इति तेन एवं प्रकारेण प्रतिपादितम्। एवं अलङ्कारं विना विधवैव सरस्वती इति केचन वदन्ति। पुनः तत्र उच्यते यथा किमपि एकं निर्जीवं प्रस्तरं भवति, निर्जीवस्य प्रस्तरस्य अलङ्करणेन यथा तत् प्रस्तरं सजीवत्वं नेत्रानन्दप्रदायकं भवति तथैव तत्र अलङ्कारस्य सन्निवेशनेन तत्र काव्यं हृन्मोदकं भवति इति अस्माकम् अभिप्रायः। सर्वेषां सर्वदा तु आनन्ददायकम् एव भवति। सौन्दर्यम् अलङ्कारः इति उच्यते, आनन्दः एव अस्माकम् अपेक्षते। मनसः आनन्दः प्रफुल्लता एव अस्माकं कृते अपेक्षते। एतत् सर्वं भवद्भिः सम्यक् परिशीलितं। तत्र अस्माकं एतादृशी ज्ञानधारा अपि पवित्रा जाता। भवादृशाः विदुषः अत्र संयोजिताः सर्वान् छात्रान् प्रचोदयन्ति इति अस्माकं प्रमोदस्य विषयः अस्ति अयम्। अलङ्कारस्य अपरमेकं किं भवति, तत्र यदि शरीरे प्राणः भवति तत्र शरीरं जीवितमिति उच्यते, जीवनम् अस्ति इति उच्यते। यदि शरीरे प्राणः न सन्ति तत्र जीवनशक्तिः नास्ति तर्हि शवशरीरता इति वर्तते। परन्तु शवशरीरेऽपि यदि आभूषणानि सन्ति तद् सुन्दरं दृश्यते एव, तत् सौन्दर्यं वर्तते एव इति। युक्ता शवशरीरता इति उच्यते, परन्तु तत्र आभूषणयुक्तेन तत् शरीरमपि सुन्दरं भवति इति एवं तत्र यद्यपि मलिनमपि हिमांशोर्लक्ष्मलक्ष्मी तनोति इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी इति उच्यते। तर्हि वल्कलं किं तत्र अलङ्कारभूषणत्वेन एव तत्र वर्तते। अलङ्कारं विना विधिवैव अर्थालङ्कारं विना विधिवैव सरस्वती इति उच्यते। अर्थालङ्काराः तत्र बहुविधाः भवन्ति। तत्र अलङ्काराणां बीजं कदाचित् उपमा रूपकं चैव दीपकं यमकं तथा इति यदा चत्वारः अलङ्काराः प्रतिपादिताः अत्र अर्थालङ्काराः एव उक्ताः। उपमा भवतु, रूपकं भवतु, दीपकं भवतु, यमकं भवतु, एतत् अर्थालङ्कार चतुष्टयम् एव तत्र अलङ्कारास्तु विज्ञेयाः चत्वारः नाटकाश्रयाः इति उच्यते। तत्र शब्दालङ्कारस्य विषये न वदति। किमर्थम् इत्युक्ते नाटकादि प्रदर्शनसमये यदि शब्दाडम्बरयुक्त काव्यानि वयं श्रावयामः प्रेक्षकान् दर्शकान् तत्र किं तेषां वैरस्यं भविष्यति इति हेतोः अत्र शब्दालङ्कारस्य निरसनं कृतम्। अपि च यदा काव्यलक्षणानां चर्चा तत्र क्रियते तत्र नाट्यशास्त्रे तत्र भूषणाक्षर संघातौ शोभा उदाहरणे तथा हेतु संशयो दृष्टान्ताः प्राप्ताभिप्राय एव च इति एवं क्रमेण 36 काव्यलक्षणानां चर्चा तेन कृता। तत्र अलङ्काराणाम् अन्येषाम् अर्थालङ्काराणां विषये उल्लेखः तेन न कृतः, परन्तु काव्यबन्धेषु 36 काव्यलक्षणानां चर्चा तेन विहिता। एतेषु काव्यलक्षणेषु तत्र भामहादिभिः परवर्त्याचार्यैः अलङ्काराणां बीजं दृष्टम्। तम् एतानि लक्षणानि स्वीकृत्य एव अर्थालङ्काराणां तत्र वृक्षारोपणं तैः कृतम्। तदपि कदाचित् उक्तं तत्र दण्डी महोदयः काव्यादर्शे
यत्र संसंगवृत्तिमूललक्षणाद्यागमान्तरे व्यावर्णितं चेष्टम् अलङ्कारतया एव संधि संध्यंग वृत्त्यंग लक्षणादि आगमान्तरे इति उक्तम्। लक्षणानि इति उच्यते। लक्षणं यद् उक्तं तत् 37 लक्षणानि यानि तत्र भरतेन उक्तानि तानि एव कदाचित् इष्टम् इति तत्र दण्डिमहोदयेन उक्तम्। अत्र आगमशब्देन नाट्यशास्त्रस्य एव ग्रहणं तेन कृतम्। परवर्ति पर्याये तत् परिभृङ्गणं जातं। तत्र काव्यस्य भेदाः तत्र निरूपिताः। भवद्भिः पौनरुक्त्यमूलकानि अलङ्काराणि, सादृश्यमूलकानि अलङ्काराणि, सादृश्येतरमूलकानि अलङ्काराणि इति एवं तत्र अलङ्काराणां भेदविषयेपि भवद्भिः साधु प्रतिपादितम्। आचार्य रूयकस्य अलङ्काराः एव अत्र रूयकस्य एव अभिमतानि अत्र श्रेष्ठानि भवन्ति, तत्र ग्राह्याणि भवन्ति। कदाचित् पौनरुक्त्यमूलकानि पौनरुक्त्यमूलकानि यथा वृत्त्यानुप्रासः, छेकानुप्रासः, पदपौनरुक्त्यमूलकानि मूलकं भवति यमकं, पदार्थपौनरुक्त्यमूलकं भवति लाटानुप्रासः, पुनरुक्तबद्धाभासः। एवमेव सादृश्यमूलकानि अलङ्काराणि अपि तत्र द्विधा विभक्तानि। वाच्यसादृश्यप्रधानानि, गम्यसादृश्यप्रधानानि च। वाच्यसादृश्यप्रधान अलङ्कारेषु भेदाभेद तुल्यप्रधानानि भवन्ति, अभेदप्रधानानि भवन्ति। भेदाभेदतुल्यप्रधानेषु उपमा, उपमेयोपमा, अनन्वयः, स्मरणम्। अभेद प्रधानेषु आरोपमूलकानि पुनः अध्यवसायमूलकानि इति पुनः द्विधा विभक्तम्। आरोपमूलकेषु रूपकं, परिणामः, सन्देहः, भ्रान्तिमान्, उल्लेखः, अपन्नुतिः इति एवं प्रकारेण बहुधा सन्ति। एवमेव न्यायमूलकानि यथा भवद्भिः शृङ्खलाबन्धमूलकानि कारणमाला, एकावळि, मालादीपकं, सारः। विरोधमूलकेषु विरोधः, विभावना, विशेषोक्तिः, समं, विचित्रम्, अधिकम्, अन्योन्यं, विशेषः, व्याघातः, अतिशयोक्तिः, असङ्गतिः, विषमम् इत्येवं प्रकारेण भवद्भिः यदुक्तं गूढार्थ प्रतीति मूलकानि यत्र एतेषु त्रिषु अंशेषु न अन्तर्भवन्ति तेषु सूक्ष्मं भवति, व्याजोक्तिः भवति, वक्रोक्तिः भवति। रसादि प्रतीति मूलकानि अपि भवन्ति, रसवदादि अलङ्काराः। तत्र कदाचित् अप्राधान्ये रसे सति रसवदादि अलङ्काराः भवन्ति। रसादि अप्रधान्यत्वे रसपदादि अलङ्काराः भवन्ति। यथा रसवद अलङ्कारः, प्रेयः अलङ्कारः, ऊर्ध्वस्वी अलङ्कारः, समाहिता अलङ्कारः, भावोदयः, भावसन्धिः, भावसबलता इत्यादि। तथैव स्वभावप्रतीतिमूलकान्यपि अलङ्काराणि प्रदर्शितानि। स्वभावम् आधारीकृत्य एते अलङ्काराः भवन्ति। यथा स्वभावोक्तिः, भाविकम्, उदात्तम् इति। मिश्रितवर्गेषु संसृष्ट्यलङ्कारः, सङ्करालङ्कारः इति एवं प्रकारेण ज्ञायते यत् तत्र अलङ्कारस्य परिसरः यथा भवद्भिः सहस्राधिकाः अलङ्काराः तत्र प्रतिभायाः अनन्त्यं प्रदर्शितं। प्रतिभायाः अनन्त्यं दृष्टपूर्वा अपि ह्यर्थाः काव्ये नव रसपरिग्रहात् सर्वे नव इवा मधुमास इव द्रुमाः इति तत्र चतुर्थोद्योते आनन्दवर्धनेन उक्तं। तत् सर्वं यदि पश्यामः शनैः शनैः परिसरः वर्धते, परंपरा वर्धते, परंपरायाः विकासः जायते। अलङ्कारस्य या परंपरा, अलङ्कारशास्त्रस्य रचनायाः या परंपरा वर्तते सा परिभृङ्गिता दृश्यते। इदानीं हाइकु इत्यादि काव्यानि बहुधा तत्र बहुभिः रच्यन्ते। कष्टं तु नास्ति, तत्र किञ्चिदेव भावं स्वीकृत्य एकं द्वयम् अक्षरद्वयं वा अक्षरत्रयं स्वीकृत्य तानि पद्यानि रच्यन्ते, परन्तु तत्रापि मधुरता अस्ति, अलङ्करणं वर्तते। एतत् सर्वं साधु भवद्भिः प्रतिपादितम्। अलङ्कारस्य विषये यदि चर्चा क्रियते तर्हि कदाचित् रात्रेः अपि समाप्तिर्न भविष्यति, दिनं गमिष्यति। परन्तु छात्राः इदानीं कदाचित् श्रुत्वा कर्णश्रान्ताः भवेयुः, श्रुतिश्रान्ताः भवेयुः। अतः भवतां कृते पुनः पुनः धन्यवादवचनानि विनिवेद्य वयं सर्वेपि कृतज्ञताः पुनः पुनः विनिवेदयामः भवद्भ्यः। इदानीं परवर्ती सोपाने वयं भवामः। धन्यवाद समर्पण सोपाने पूज्य पूजायाः व्यतिक्रमः कदापि न भवेत्। आतिथ्यानां सत्कारः करणीयः। अतः सत्कारार्थं धन्यवादः। किञ्चित् अत्र अलङ्कारः यद्यपि उपकारकाः एव अलङ्क्रियते अनेन इति उत्पत्त्या, तथापि क्वचित् रसोपकारकाः न भवन्ति चेदपि काव्ये अलङ्काराणां स्थितिः भवति इति मम्मटस्य आशयः इति कथनस्य तात्पर्यम्।
सत्यं सत्यं भवद्भिः षोडा उक्तं तत् सम्यक् भवद्भिः। तर्हि इदानीं सर्वेषाम् आगतानाम् अतिथीनां तत्र सत्कारं विधातुम् अहं निवेदयामि। नृसिंहनाथ गुरुमहोदयाः सन्ति खलु? बुद्धेश्वर षडङ्गी महाभागाः अस्तु, धन्यवाद समर्पणं कुर्वन्तु इति। बहुशोभनं भवद्भिः एव उपस्थापितम्। उभयोः संवादः अपि समीचीनः। राघवेन्द्र भट्ट महोदयास्तु तलस्पर्शी विद्वांसः किल, काव्यप्रकाशादिग्रन्थे रसगंगाधरे च इमे तलस्पर्शी विद्वांसः विशेषतया ध्वनितत्त्वस्य उपस्थापने इमे समर्थाः युवानः सन्ति। अस्तु, बहु धन्यवादाः। इदानीमत्र अस्माकं व्यासश्री परिवारस्य अस्मिन् कार्यक्रमे ये समागताः सन्ति आचार्याः, विशेषतः अस्माकं ये मुख्य उपदेष्टारः आचार्य हरिकृष्ण सत्पथी महोदयाः, अस्माकं गुरव स्वागत भाषणेन अस्मान् कृतार्थीकृतवन्तः आचार्य प्रमोदचन्द्र मिश्र महोदयाः, अद्य आधार पुरुषत्वेन अस्माकं मित्रमणयः काव्यभास्कर भास्वन्तः इमे राघवेन्द्र भट्ट महोदयाः, संयोजकाः भवन्ति कविशार्दूलः अलङ्कारिकाः सोमनाथ दास महोदयाः, नान्दीवाक्येन अस्मान् प्रोत्साहितवन्तः आचार्य दुर्गाशरण रथ महोदय, अन्येपि बहवः विद्वांसः अत्र सन्ति। आचार्य राधा माधव दास महोदय, रघुनाथ पंडा महोदयाः, आचार्यः प्रशांत कुमार महला महोदयाः, आचार्यः कुलदीप कुमार महोदयाः, आचार्य रंजित बेहरा महोदयाः, अन्येपि ये अत्र सन्ति। सर्वेभ्यः धन्यवाद वाक्यं व्याहरामि। इदानीं शान्तिपाठार्थम् अहम् अनुरुन्धे अस्माकं व्यासश्री परिवारस्य ये निर्देशकाः सन्ति आचार्य उमाकान्त पंडा महोदयाः, ये तु शान्तिपाठं कुर्वन्तु। आगामिनि सप्ताहे वयं तावत् काव्यदोषविषये पश्यामः। काव्यदोषः इति इदानीं शान्तिपाठस्य कालः। हरिः ओम्। वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसा पुरस्तात् तुमे कविरित्वा मृत्युमाङ्गीति नन्या पन्थाभिद्यते अयनाय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम।